मित्रा वरुणा सजेथे स्वाहा ओम समुद्रादोर्मिर्मधुमाङ्गुदानगुपांशनाशमृतत्वमानड कृतस्य नाम गुह्यैरस्य दिपादेवानामृतस्य नाभिः वयं नाम प्रप्रवामा कृतस्यास्मिन् यत्ते धारयामानमोभिः उपब्रह्माणवच्छस्तमानञ्चतुशृङ्गो मेद्गौर एतत् चत्वारि शृङ्गात्रयो अस्य नादाद्वे शीर्षे सप्तहस्तासोऽस्य त्रिधाबद्धोरवीति महोदेवो मध्याङ्गाविवेद मूर्धानम् दिवो अतिमृदुव्यावैश्वानरमृताय जातमग्निम् कविम् सम्राजमतिनामासन्नापात्रम् जलयम् देवाः ॐ पुनस्वादित्या रुद्रामसमस्तमिम् ददाम् पुनर्ब्रह्माणोपदुनीतयत्रेः कृतेन तन्तनुभो वर्धयस्वसत्याः सन्तुयुजगानस्य कामाः ॐ पूर्णावरविपरापदतु पूर्णा पुनरापाताम् वस्ते मुविघ्नेनामहैतमूर्जम् सदकृतो ॐ सप्तदे अग्ने समिधः सप्तरिक्वा सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्राः सप्तधात्वा इदं तु सप्तयोनेना प्रणस्वा हृदेन ॐ धामम् ते विश्वम् भुवनमधिश्रितमन्दः समुद्रे हत्या अन्तरायुषे अपामनीके समिधेयाभृतस्तमश्चामधूमम् दन्तऊर्मिम् स्वाहा ओषधयः संवरम् ते सोमेन सहरात्या यस्मै गुणोदि ब्राह्मणस्तम्राजन् वारयामसे स्वाहा ॐ याः फलनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रदूतास्तानो मुञ्चन्त्वं नाथः स्वाहा ॐ अग्ना विष्णु सजोषसे मावरधं तु वाङ्गिरः जुम्नेर्वादे विनागरम् वादश्च मे प्रसवश्च मे प्रियदिश्च मे प्रियश्च मे धीतश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे शुद्धिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे चित्तं च महाधेदं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनूश्च मे शर्म च मे वरम च मे इंगाल च मे स्थान च मे परोगम च मे शरीराण च मे ज्येष्ठं च म आदिपत्यं च मे मन्यस्य मे भावस्य मे मस्य मे मस्य मे देवा च मे महिमा च मे परिमा च मे प्रतिमा च मे पुष्पा च मे द्रावजा च मे रुद्धं च मे रुद्यश्च मे सत्यं च मे श्रद्धा च मे जगत्स मे धनं च मे वसश्च मे देशश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यश्च मे सुगं च मे सुवदं च मे वृद्धं च मे रुद्यश्च मे क्लप्तं च मे क्लप्तिश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सोमनश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे